श्रीगुरुभ्यो नमः श्रीरामपञ्चरत्नं कञ्जातपत्राय तलोचनाय कर्णावतंसोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय विद्युन्निबाम्भोदसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावताराय विरोधिहं त्रे नमोऽस्तु रामाय सलक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय पीताम्बरालङ्कृतमध्यकाय पीतामहेन्द्रामरवन्दिताय पित्रे स्वभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय नमो नमस्ते खिलपूजिताया, नमो नमश्चन्द्रनिभाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम् इति श्रीरामकर्णामृतान्तर्गतं श्रीरामपञ्चरत्नम् నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి